Spine straight. Close your eyes. Take a deep breath in and exhale. Take a deep breath in and exhale. Take a deep breath in. Hold it back. Oh, oh, oh. गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पतान शृण्वन्नोतिभिः सीदसादनम् ॐ श्रीमहागणपतये नमः। वर्णानामर्थसङ्घानां रसानां छन्दसामपि मङ्गलानां च कर्तारौ वन्दे वाणी विनायकौ भवानी शङ्करौ वन्दे श्रद्धा विश्वासरूपिणौ याभ्यां विना न पश्यन्ते सिद्धा स्वान्तस्थमीश्वरम् वन्दे बोधमयं नित्यं गुरुं शङ्कररूपिणम् यमाश्रितो हि वक्रोऽपि चन्द्रः सर्वत्र वन्द्यते नीलाम्बुजश्यामलकोमलाङ्गम् सीता समारोपितवामभागम् पाणौ महासायकचारुचापम् नमामि रामं रघुवंशनाथम् लालदेहलालीलसे अरुधरि लाललङ्गूर वज्रदेह दानवदलन जय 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 कपिसूर यत्र यत्र रघुनाथ कीर्तनम् तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनम् मारुतिं नमत राक्षसान्तकम् मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। रामं रामानुजं सीतां भरतं भरतानुजं सुग्रीवं वायुसूनुं च प्रणमामि पुनः पुनः। नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रयमानिलेभ्यः नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः आञ्जनेयमतिपाटलाननं काञ्चनाद्रिकमनीयविग्रहम् पारिजाततरुमूलवासिनं भावयामि पवमाननन्दनम् अञ्जनीनन्दनं वीरं जानकीशोकनाशनं कपीशमक्षहन्तारम् वन्दे लङ्काभयङ्करम् बुद्धिर्बलं यशोधैर्यं निर्भयत्वमरोगता अजाड्यं वाक्पटुत्वं च हनुमत्स्मरणात् भवेत्। ॐ आञ्जनेयाय विद्महे वायुपुत्राय धीमहि तन्नो हनुमत् प्रचोदयात्। गोष्पदीकृतवाराशिं मशकीकृतराक्षसम् रामायण महामाला रत्नं वन्दे नीलात्मजम् शान्तं शाश्वतमप्रमेयम् अनघम् निर्वाणशान्तिप्रदम् ब्रह्मा शम्भुफणीन्द्रसेव्यमनिशम् वेदान्तवेद्यं विभुम् रामाख्यं जगदीश्वरं सुरगुरुं
मायामनुष्यं हरिं वन्देऽहं करुणाकरं रघुवरं भूपालचूडामणिम् नान्या स्पृहा रघुपते हृदये स्मदीये सत्यं वदामि च भवानखिलान्तरात्मा भक्तिं प्रयच्छ रघुपुङ्गवनिर्भरां मे कामादिदोषरहितं कुरु मानसं च अतुलितबलधामं हेमशैलाभदेहम् धनुजवनकृशानं ज्ञानिनामग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि. Pranams to the Lord. Pranams to all the Mahatmas in tonight's Sundarakandam session from Valmiki. With his immense blessings, we have completed quite a lot versus last time, which I was surprised. I stood for the class that we have reached at 85 verses. We continue with the same speed. And I don't see any newcomers join today. So most of us, we've been now chanting for quite some time. So probably you might not need the explanations which I give after each shloka, but nevertheless, if you need, you can interrupt the class in between and ask for explanation for pronunciation. And otherwise, we continue the class. So it could be little on a little faster speed, so we might cover some more verses. But that's not the intention that to finish up. Those who have a doubt in the middle of class, just stop the class and ask. So, yeah, those who want to volunteer, raise hands, then we go ahead. So seeing the number of hands raised, I'll distribute the verses accordingly. So later on, don't raise late because I have already planned in the mind how many verses to take each verse. Okay, so I see only 5 hands. Only 5 hands are there, so let's go ahead. Lataji, we start first with you. Sorry. Number 66. Yeah, in that Prathama Sarga only, right? We have to finish 86, no? So yeah, number 86. Did I say 56? No, 86. नागाश्चतुष्टुभुर्यक्षा रक्षांसि विविधानि च नागाश्चतुष्टुभुर्यक्षा रक्षांसि विविधानि च प्रेक्ष्य सर्वे कपिवरं सहसा विगतक्लमम् प्रेक्ष्य सर्वे कपिवरं सहसा विगतक्लमम्. Finished. Oh, I finished it. I thought you didn't get it? No, you have to chant the whole verse. Oh, yeah. No, I thought it was going like how we did Bhagavatam, no? So that's why. नागाश्चतुष्टुभुर्यक्षा रक्षांसि विविधानि च प्रेक्ष्य सर्वे कपिवरं सहसा विगतक्लमम्. So if anybody wants to stop at this point and ask anything, can ask if not understood anything. Otherwise, we are continuing. Huh? So like example, vigataklamam, that taklamam will have an extra ka. That ta is a dvitva. So do keep the ears sharp enough to accommodate the dvitva sounds. Vigataklamam, taklama, ta is a rasva sound, kla is a conjunct. So ta will have a pressure. So we are not going to now discuss because we have discussed in past few sessions, but you have doubts, please stop the class and ask. Okay. Anybody can unmute themselves and ask. Okay. Let's go ahead. नागाश्चतुष्टुभुर्यक्षा रक्षांसि विविधानि च प्रेक्ष्य सर्वे कपिवरं सहसा विगतक्लमम् तस्मिन् प्लवगशार्दूले प्लवमाने हनूमति तस्मिन् प्लवगशार्दूले प्लवमाने हनूमति इक्ष्वाकुकुलमानार्थी चिन्तयामास सागरः इक्ष्वाकुकुलमानार्थी चिन्तयामास सागरः तस्मिन् प्लवगशार्दूले प्लवमाने हनूमति
इक्ष्वाकुकुलमानार्थी चिन्तयामास सागरः तस्मिन् प्लवगशार्दूले प्लवमाने हनूमति इक्ष्वाकुकुलमानार्थी चिन्तयामास सागरः. So please pay attention where the dirgha is going. We are pulling it. Shardule, Hanu, and then when we said Mati, the T was short, so we have placed it short. So yes, please be attentive, everyone. And if you have doubts, ask. Okay. So I'm just reminding one by one the nuances so that later on, when I don't say it, it is automatically understood. Okay. साहाय्यं वानरेन्द्रस्य यदि नाहं हनूमतः साहाय्यं वानरेन्द्रस्य यदि नाहं हनूमतः नाहं मकार करिष्यामि भविष्यामि सर्ववाच्यो विवक्षताम् करिष्यामि भविष्यामि सर्ववाच्यो विवक्षताम् साहाय्यं वानरेन्द्रस्य यदि नाहं हनूमतः करिष्यामि भविष्यामि सर्ववाच्यो विवक्षताम् करिष्यामि भविष्यामि. The shakaras, we need to keep very crisp murdani sakaras to sound that chanting nice. साहाय्यं वानरेन्द्रस्य यदि नाहं हनूमतः करिष्यामि भविष्यामि सर्ववाच्यो विवक्षताम् अहमिक्ष्वाकुनाथेन सगरेण विवर्धितः अहमिक्ष्वाकुनाथेन सागरेण विवर्धितः इक्ष्वाकुसचिवश्चायं तन्नार्हत्यवसादितुम् इक्ष्वाकुसचिवश्चायं तन्नार्हत्यवसादितुम् अहमिक्ष्वाकुनाथेन सगरेण विवर्धितः इक्ष्वाकुसचिवश्चायं इक्ष्वाकुसचिवश्चायं तन्नार्हत्यवसादितुम् अहमिक्ष्वाकुनाथेन सगरेण विवर्धितः इक्ष्वाकुसचिवश्चायं तन्नार्हत्यवसादितुम् तथा मया विधातव्यं विश्रमेत यथा कपिः तथा मया विधातव्यं विश्रमेत यथा कपिः शेषं च मयि विश्रान्तः सुखी सोऽतितरिष्यति शेषं च मयि विश्रान्तः सुखी सोऽतितरिष्यति तथा मया विधातव्यं विश्रमेत यथा कपिः शेषं च मयि विश्रान्तः सुखी सोऽतितरिष्यति Sukhi so tita so if because it's a dirgha sound, if we hold it so long, then titari, shrati, which are all the rasvas, we will be able to fit the rasva sounds into it. So titarishyati. So we are holding titari, all short sound, shyati. So you can try that again. Okay. तथा मया विधातव्यं विश्रमेत यथा कपिः शेषं च मयि विश्रान्तः सुखी सोऽतितरिष्यति. Correct. From that sukhi, ki, so if you hold over there, titari will happen very easily to fit the tune. तथा मया विधातव्यं विश्रमेत यथा कपिः शेषं च मयि विश्रान्तः सुखी सोऽतितरिष्यति इति कृत्वा मतिं साध्वीं समुद्रश्छन्नमंभसि इति कृत्वा मतिं साध्वीं समुद्रश्चन्नमंभसि हिरण्यनाभं मैनाकमुवाच गिरिसत्तमम् हिरण्यनाभं मैनाकमुवाच गिरिसत्तमम् इति कृत्वा मतिं साध्वीं समुद्रश्छन्नमंभसि हिरण्यनाभं मैनाकमुवाच गिरिसत्तमम्. Yeah, that Samudraschanna
So the shakara sound has to come sh. Many people will try to chant ch over there because, and the channa they will make cha, samudra channa will happen. So make sure sh is kept sh, cha mahaprana is kept ch and not alpa prana cha. Channa, cha will also have a pressure of dvitva because double na is there of channa. Is channam ambhasi, maintaining the mahaprana of bha and keeping c crisp short at the ending. So little tricky word. So you can break samudrash, samudrash, samudras, channa, channa, channam ambhasi. So channam ambhasi. So break it, practice and then add it all. इति कृत्वा मतिं साध्वीं समुद्रश्छन्नमम्भसि हिरण्यनाभं मैनाकमुवाच गिरिसत्तमम् त्वमिहासुरसङ्घानां देवराज्ञा महात्मना त्वमिहासुरसङ्घानां देवराज्ञा महात्मना पातालनिलयानां हि परिघः सन्निवेशितः पातालनिलयानां हि परिघः सन्निवेशितः I think I said दीर्घारि पातालनिलयानां हि परिघः सन्निवेशितः पातालनिलयानां हि परिघः सन्निवेशितः त्वमिहासुरसङ्घानां देवराज्ञा महात्मना पातालनिलयानां हि परिघः सन्निवेशितः. So this Sanghana, many people will miss the Mahaprana, will say Sanghana, it is not Sangha, Sangha, and even Parigha, it is Mahaprana and not Parigha. These two areas are common mistake areas. Swamihasura Sanghanan Devarajna Mahatmana Patala Nilayanam hi Parighas Sanniveshitaha Swameshanyata Viryanam पुनरेवोत्पतिष्यताम् त्वमेषान्यातवीर्याणां पुनरेवोत्पतिष्यताम् पातालस्य प्रमेयस्य द्वारमावृत्य तिष्ठसि पातालस्य प्रमेयस्य द्वारमावृत्य तिष्ठसि Don't stop at prameyasya as a pada break because that sya is a dvitva sound. Patalasya patalasya पातालस्य प्रमेयस्य द्वारमावृत्य तिष्ठसि त्वमेषान्यातवीर्याणां पुनरेवोत्पतिष्यताम् पातालस्य प्रमेयस्य द्वारमावृत्य तिष्ठसि प्रमेयस्य द्वार, that is a dvitva over there, mark it and give tishtasi, t short, sh murdhani, tha mahaprana, c short. So many times to cut it at half it becomes problem for many, and then to fit the tune one of the things will become dirgha or the tha will become alpa prana ta. So separately practice tishtasi, tishtasi, because sh also has to come and tha also has to come, and to maintain it as alpa prana, when like this murdhani comes or a mahaprana comes, to maintain it at alpa, that swara, hrasva swara, it becomes tough. So practice that word separately. त्वमेषान्ज्ञात वीर्याणां पुनरेवोत्पतिष्यताम् पातालस्य प्रमेयस्य द्वारमावृत्य तिष्ठसि तिर्यगूर्ध्वमधश्चैव शक्तिस्ते शैलवर्धितुम् तिर्यगूर्ध्वमधश्चैव शक्तिस्ते शैलवर्धितुम् तस्मात् संचोदयामि त्वामुत्तिष्ठ गिरिसत्तम तस्मात् संचोदयामि त्वामुत्तिष्ठ गिरिसत्तम तिर्यगूर्ध्वमधश्चैव शक्तिस्ते शैलवर्धितुम् तस्मात् संचोदयामि त्वामुत्तिष्ठ गिरिसत्तम. ठकार महाप्राण. Which one?
Yeah. I made a mistake. I said Uttishta, I think, by mistake. Yeah, I realized it. Yeah. You Say want that me to again. repeat? Yes. Okay. तिर्यगूर्ध्वमधश्चैव शक्तिस्ते शैलवर्धितुं तस्मात् सञ्चोदयामि त्वामुत्तिष्ठ गिरिसत्तम. Correct. Tirya Gurdhva. See, Gurdhva, we are holding that dirgha. Tirya Gurdhva Madhaschaiva Shaktiste Shaila Vardhitum Tasmat Sanchodayami Tvam Uttishta Giri Sattama. Tirya Urdhva, that Dhva is a Mahaprana. Adhaschaiva, that Dha is a Mahaprana. Vardhitum, that Dha is a Mahaprana. Uttishta, that Dha is a Mahaprana. So when a Mahaprana comes like this in between mantras many times, if we get all the Mahapranas correct, the sound of that mantra is different. It gets powerful. And there would be some purposes when such repetitions or alliterations would happen of Mahaprana. So when we want the more power, the bala in that mantra, it would come. The placing of the words or the usage of the alphabets would be like that. So we have to be mindful. We'll do one more for you, Lataji, so you'll complete your 10 verses. Sa esha kapi shardulastvamuparyeti viryavan. तयेष कपिशार्दूलस्त्वामुपर्येति वीर्यवान् Hanuman Rama Karyarthi Bhima Karma Khamaplutah. हनूमान् रामकार्यार्थी भीमकर्मा खमाप्लुतः स एष कपिशार्दूलस्त्वामुपर्येति वीर्यवान् हनूमान् रामकार्यार्थी भीमकर्मा खमाप्लुतः. Thank you, Lataji. स एष कपि शार्दूलत्वामुपर्येति वीर्यवान् हनूमान् रामकार्यार्थी भीमकर्मा खमाप्लुतः. Radha Krishna, say 96 to 105. अस्य साह्यं मया कार्यमिक्ष्वाकुकुलवर्तिनः अस्य साह्यं मया कार्यमिक्ष्वाकुकुलवर्तिनः मम इक्ष्वाकवः पूज्याः परं पूज्यस्तमास्तव. मम इक्ष्वाकवः पूज्याः परं पूज्यतमास्तव अस्य साह्यं मया कार्यमिक्ष्वाकुकुलवर्तिनः मम इक्ष्वाकवः पूज्याः परं पूज्यतमास्तव. Perfect. अस्य साह्यं मया कार्यमिक्ष्वाकुकुलवर्तिनः मम इक्ष्वाकवः पूज्याः परं पूज्यस्तमास्तव. So, Ikshvakukula, that kuku, rasva sound to maintain, and this puja, to make deliberate pauses over there to get dirgha. So we have to be mindful when such words repeat and where to finish faster when it is a rasva, where to hold when it is a dirgha. 97. Kuru sachivyam nanah karyamatikramet. कुरु साजिव्यमस्माकं ननः कार्यमधिक्रमे. Only two. Nanah. ननः कुरु साजिव्यमस्माकं ननः. So So what you do? कुरु Asmakanna. Kuru sachivyam nanah karyam. कुरु साजिव्यमस्माकं ननः कार्यमधिक्रमेत्. It has not come. It has come triple na only. Na. कुरु साजिव्यमस्माकं ननः. Sorry. ननः Now what is happening? कार्यमधिक्रमेत्. Nana. You're saying na and then you're saying nana. So only one na and then say na. Na. कुरु साजिव्यमस्माकं sorry, कुरु साजिव्यमस्माकं कुरु We'll do one thing for साजिव्यमस्माकं. you. Okay. Kuru sachivyam asmakan.
कुरु साजिव्यमस्मागन् Nana. yeah. Nana Na- Nana. nana No, nana you just repeat only so much. Nana. nana yeah. Nana. Nana Nana. nana कार्यमतिक्रमेत्. कार्यमतिक्रमेत् ननः कुरु कार्यमतिक्रमेत्. ननः कार्यमतिक्रमेत् पुरुषाचेव्यमस्माकं ननः कार्यमतिक्रमेत्. कुरु साजिव्यमस्मागन्ननः कार्यमतिक्रमेत् Perfect. कर्तव्यमकृतं कार्यं सतामन्युमुदीरयेत्. कर्तव्यम कर्तव्यम कर्तव्यमकृतं कार्यं सदां मन्युमुदीरयेत् Correct. कुरु कुरु साजिव्यमस्मागन्ननः कार्यमधिक्रमेत् Correct. कर्तव्यमकृतं कार्यं सदां मन्युमुदीरयेत् Perfect. पुरुषाचेव्यमस्माकं ननः कार्यमतिक्रमेत्. कर्तव्यमकृतं कार्यं सतां मन्युमुदीरयेत्. सलिलादूर्ध्वमुत्तिष्ठ तिष्ठ त्वेष कपिस्त्वयि. Shakara and Thakaras. सलिलादूर्ध्वमुत्तिष्ठ तिष्ठ त्वेष कविस्त्वयि Mahaprana has not come. सलिलादूर्ध्वमुत्तिष्ठ तिष्ठस्त्वेष Tishta and Uttishta. Uttishta, Tishta. सलिलादूर्ध्वमुत्तिष्ठ तिष्ठत्वेष Okay, so कविस्त्वयि we'll do only the word Tishta. तिष्ठ That is the pressure. सलिलादूर्ध्वमुत्तिष्ठ तिष्ठत्वेष कविस्त्वयि So it has not happened. We need to work on that tha. Because when the shakara is coming, that tha mahaprana is not happening. Asmakamatithishchaiva pujyascha plavatam varaha. अस्मागमदिश्चैव पूज्यश्च प्लवतां वरः So don't pause सलिल at pujyascha because that cha will be dvitva. Pujyascha plavatam varaha. अस्मागमदिश्चैव पूज्यश्च प्लवतां वरः Correct. Atithi is that tha. If you can get mahaprana, it will be nice. Atithi. सलिलादूर्ध्वमुत्तिष्ठ तिष्ठत्वेष कवित्वयि अस्माकमदितिश्चैव पूज्यश्च प्लवतां वरः So everybody can mark this word. Need practice for shakara, shakara, and that also vitva. And that atithi, that tha mahaprana also has to come. Okay. Salila durdhva du dirgha dhva mahaprana muttishta tishthatvesha tha mahaprana and also dvitva. Tishthatvesha again sha murdhani. So this work mark for practice. It will not come easy unless you pick up one alphabet and do kapistvai. Then asmakamatithi. Ti and thi. Alpaprana, Mahaprana has to follow. Atithi, mostly I'm hearing, but Atithi is not there. Atithi. Atithi. Then Shakara and Chakara. So whenever this comes, most of people say both as Chakara. Atithish also has to be heard. Chaiva, that also has to be heard. Then Pujyascha. Pu dirgha, ja half year, jya sound, yo ending sound has to be heard. And then add shakara and chakara. Otherwise, many will say pujyacha. So it won't, that many people have the habit of missing the sh and make it as double cha. Pujyascha, not pujyascha. Pujyascha. Jya sound has to come. And that cha will be a dvitva. Chap plavatam varaha. Anuswara, Zamakara and Va.
So mark this for practice. As so many things are there in this 98 number. सलिलादूर्ध्वमुत्तिष्ठ तिष्ठत्वेष कपिस्त्वयि अस्माकमतिथिश्चैव पूज्यश्च प्लवतां वरः चामी दीर्घ चामीकरमहानाभदेव गन्धर्वसेवित चामीकरमहानाभदेव गन्धर्वसेवित हनूमांस्त्वयि विश्रान्तस्ततः शेषं गमिष्यति हनूमांस्त्वयि विश्रान्तस्तदशेषं गमिष्यति चामीकरमहानाभदेव गन्धर्वसेवित हनूमांस्त्वयि विश्रान्तस्तदशेषं गमिष्यति Perfect. चामीकरमहानाभदेव गन्धर्वसेवित हनूमां स्वयि विश्रान्तस्ततः शेषं गमिष्यति हनूमां one nasal has to come and that chandra bindu and maum sway. Okay. काकुत्स्थस्यान्दृशंस्यं च मैथिल्याश्च विवासनम् काकुत्स्थस्यान्नृशंस्यं च मैथिल्याश्च विवासनम् श्रमं च प्लवगेन्द्रस्य समीक्ष्योत्थातुमर्हसि श्रमं च प्लवेगेन्द्रस्य श्रमं च प्लवगेन्द्रस्य समीक्षोत्थातुमर्हसि this hrasva श्रमं समीक्ष्योत्थातुमर्हसि cut the sound श्रमं च प्लवगेन्द्रस्य समीक्षोत्थातुमर्हसि काकुत्स्थस्यान्नृशंस्यं च मैथिल्याश्च विवासनम् श्रमं च प्लवगेन्द्रस्य समीक्षोत्थातुमर्हसि Dru, Shau, Anuswaras Vakara, Siancha Anuswaras Nyakara, Maithi Tha Mahaprana. Maithilya, he will have a pressure also of Dvitva because La is a conjunct. Shraman Chaplava, Anuswaras Nakara, Chaplava Dvitva. So again, to mark over there to get the first Ka Kut Stha. Kakut, that half the sound has to be heard and the th sound also has to come. Kakut. So that pronunciation is missed generally. Kakutsthasya nrushamsyancha maithilyascha shramancha plavageta. So many things are there in this verse also. 100. So we have reached our first 100 verses. Yay! काकुत्स्थस्यानृशंस्यं च मैथिल्याश्च विवासनम् श्रमं च प्लवगेन्द्रस्य समीक्ष्योत्थातुमर्हसि हिरण्यगर्भो मैनाको निशम्य हिरण्यगर्भो मैनाको निशम्य लवणाम्भसः हिरण्यगर्भो मैनाको निशम्य लवणाम्भसः उत्पपात जलात्तूर्णं महाद्रुमलतावृतः उत्पपादजलात्तूर्णं महाद्रुमलतावृतः हिरण्यगर्भो मैनाको निशम्य लवणाम्भसः उत्पपादजलात्तूर्णं महाद्रुमलतावृतः Very good. हिरण्यगर्भो मैनाको निशम्य लवणाम्भसः उत्पपात जलात्तूर्णं महाद्रुमलतावृतः लवणाम्भसा don't miss the bha mahaprana there. ससागर जलं भित्त्वा बभूवात्युच्छ्रितस्तदा ससागरजलं भित्त्वा बभूवात्युच्छ्रितस्तदा First ba is alpa prana. Babhu, that is only mahaprana. ससागरजलं भित्त्वा बभूवात्युच्छ्रितस्तदा Correct.
यथा जलधरं भित्त्वा दीप्तरश्मिर्दिवाकरः यथा जलधरं भित्त्वा दीप्तरश्मिर्दिवाकरः ससागरजलं भित्त्वा बभूवात्युच्छ्रितस्तदा यथा जलधरं भित्त्वा दीप्तरश्मिर्दिवाकरः दीप्त दीर्घ रश्मि शॉर्ट यथा जलधरं भित्त्वा दीप्तरश्मिर्दिवाकरः करेक्ट ससागर जलं भित्त्वा बभूवात्युच्छ्रितस्तदा यथा जलधरं भित्त्वा दीप्तरश्मिर्दिवाकरः बभूवात्युच्छ्रित that cha mahaprana has to come over there Samahatma muhurtena parvatah salilavritah समहात्मा मुहूर्तेन पर्वतः सलिलावृतः दर्शयामास शृङ्गाणि सागरेण नियोजितः दर्शयामास शृङ्गाणि सागरेण नियोजितः समहात्मा मुहूर्तेन पर्वतः सलिलावृतः दर्शयामास शृङ्गाणि सागरेण नियोजितः Very good. Samahatma muhurtena parvatah salilavritah darshayamasa shringani sagarena niyojitah शातकुम्भमयै शृङ्गैः सकिन्नरमहोरगैः शादकुम्भमयै शृङ्गैः सकिन्नरमहोरगैः So where are double na when I've said kinnara? That anuswara has to be written as nakara. By the rule, when that swara is there, so that anuswara is going to be na. So kinnara is a double na sound. Where is double na? One is gone as anuswara and the one full na it is that. Adityodaya sankashairulikadbhirivambaram. आदित्योदयसङ्काशैरुल्लिखद्रिवाम्बरम् उल्लिख महाप्राणाभि उल्लिखद्भिर्वाम्बरम् आदित्योदयसङ्काशैरुल्लिखद्भिरिवाम्बरम् शादकुम्भमयै शृङ्गैः शादकुम्भमयै शृङ्गैः सकिन्नरमहोरगैः आदित्योदयसङ्काशैरुल्लिखद्भिरिवाम्बरम् आदित्योदय सङ्काशैरुल्लिखद्भिरिवाम्बरम् शातकुम्भमयै शृङ्गैः सकिन्नरमहोरगैः आदित्योदय सङ्काशैरुल्लिखद्भिरिवाम्बरम् 10th one, the last one for you, Radhakrishnan ji. तस्य जाम्बूनदैः शृङ्गैः पर्वतस्य समुत्थितैः तस्य जाम्बूनदैः शृङ्गैः पर्वतस्य समुत्थितैः theta, so that is the mahaprana, tricky over there. तस्य जाम्बूनदैः शृङ्गैः पर्वतस्य समुत्थितैः Correct. आकाशं शस्त्रसङ्काशमभवत् काञ्चनप्रभम् आकाशं शस्त्रसङ्काशमभवत् काञ्चनप्रभम् तस्य जाम्बूनदैः शृङ्गैः पर्वतस्य समुत्थितैः आकाशं शस्त्रसङ्काशमभवत् काञ्चनप्रभम् Excellent. Thank you, Radhakrishnan ji. Shobha ji. तस्य जाम्बूनदैः शृङ्गैः पर्वतस्य समुत्थितैः
आकाशं शस्त्रसङ्काशमभवत् काञ्चनप्रभं जाम्बूदीर्घ नदैः शृङ्गैः visargas first shakara, second visarga fakara. Samut, half the is alpa prana. Thi, mahaprana. And taihi, alpa prana. Half means alpa prana, mahaprana, alpa prana. Samuthitaihi. So the tongue becomes lazy to say that mahaprana because convenient to say samuthitaihi. Because the we are already saying. So we'll have to bring the mind connection to that alphabet pressure, what's going out from the mouth. Samuthitaihi. So mark that. This needs to be samuthitaihi. We'll have to practice it separately so that when we're chanting in flow, it will come. So such words pick up and chant separately. Okay. तस्य जाम्बूनदैः शृङ्गैः पर्वतस्य समुत्थितैः आकाशं शस्त्रसङ्काशमभवत् काञ्चनप्रभम्. शोभाजी, next 10 verses. जातरूपमयैः शृङ्गैर्भ्राजमानैर्महाप्रभैः जातरूपमयैः शृङ्गैर्भ्राजमानैः स्वयं प्रभैः. You have Swayam Prabhay, read over there like that only what you have. Over here I have Mahaprabhay. It doesn't make difference. Aditya Shata Sankasha Sobhavad Giri Sattamaha. आदित्य शतसङ्काशः सोऽभवद्गिरिसत्तमः जातरूपमयैः शृङ्गैर्भ्राजमानैः स्वयं प्रभैः आदित्य शतसङ्काशः सोऽभवद्गिरिसत्तमः. Good. Jatarupamay Shृङ्गैर्भ्राजमानैर्महाप्रभैः Aditya Shata Sankasha Sobhavad-giri Sattamaha Samutthitam-sangena Hanumanagratasthitam. समुत्थितमसङ्गेन हनुमानग्रतस्थितम् मध्ये लवणतो यस्य विघ्नोऽयमिति निश्चितः. मध्ये लवणतो यस्य विघ्नोऽयमिति निश्चितः समुत्थितमसङ्गेन हनुमानग्रतस्थितम् मध्ये लवणतो यस्य विघ्नोऽयमिति निश्चितः. Perfect. Samuthita. So again that samuthitaihi. Now it is samuthita. It will haunt us again and again till we get it correct. Samuthitama-sangena Hanumanagratasthitam Madhye lavanato yasya vighnoyamiti nishchitaha Satamuchritamatyartham mahavego mahakapihi. सतमुच्छ्रितमत्यर्थं महावेगो महाकपिः पुरसा पातयामास जीमूतमिव मारुतः. उरसा पातयामास जीमूतमिव मारुतः सतमुच्छ्रितमत्यर्थं महावेगो महाकपिः उरसा पातयामास जीमूतमिव मारुतः. Good. Satamuchritamatyartham mahavego mahakapihi urasa patayamasa jeemutamiva marutaha satadasaditastena kapina parvatotamaha. सतथा सातितस्तेन कपिना पर्वतोत्तमः. You have tatha and not tada. I have satatha patitastena. Okay, so you have over here tada sadhutastena. Okay, you read it how you have. Buddhva tasya harirvegam jaharshacananadacha. बुद्धा तस्य हरिर्वेग Buddhva va. बुद्ध्वा तस्य हरिर्वेगं जहर्षचननाद च सतथा पातितस्तेन कपिना पर्वतोत्तमः बुद्ध्वा तस्य कपेर्वेगं
बुद्ध्वा तस्य हरिर्वेगं जहर्ष च ननाद च ततदासादितस्तेन कपिना पर्वतोत्तमः बुद्ध्वा तस्य हरेर्वेगं जहर्ष च ननाद च तमाकाशगतं वीरमाकाशे समुपस्थितः तमाकाशगतं वीरमाकाशे समुपस्थितः पीतो हृष्टमना वाक्यमब्रवीत् पर्वतः कपिम् प्रीतो हृष्टमना वाक्यमब्रवीत् पर्वतः कपिम् तमाकाशगतं वीरमाकाशे समुपस्थितः प्रीतो हृष्टमना वाक्यमब्रवीत् पर्वतः कपिम् वेरी गुड तमाकाशगतं वीरमाकाशे समुपस्थितः प्रीतो हृष्टमना वाक्यमब्रवीत् पर्वतः कपिम् मानुषं धारयन् रूपमात्मनः शिखरे स्थितः मानुषं धारयन् रूपमात्मनः शिखरे स्थितः दुष्करं कृतवान् कर्म त्वमिदं वानरोत्तम दुष्करं कृतवान् कर्म त्वमिदं वानरोत्तम मानुषं धारयन् रूपमात्मनः शिखरे स्थितः दुष्करं कृतवान् कर्म त्वमिदं वानरोत्तम कर्मत्व there is a ditva over there मानुषं धारयन् रूपमात्मनः शिखरे स्थितः दुष्करं कृतवान् कर्म त्वमिदं वानरोत्तम निपत्य मम शृङ्गेषु सुखं विश्रम्य गम्यताम् I've got it a bit different here. Yes, you can. निपत्य मम शृङ्गेषु विश्रमस्व यथा सुखं No सुखम् problem. Same it is. राघवस्य कुले जातैरुदधिः परिवर्धितः राघवस्य कुले जातैरुदधिः परिवर्धितः जातैः उदधि सो उदधि जातैः उदधि जातैरुदधिः परिवर्तितः राघवस्य कुले जातैरुदधिः परिवर्धितः निपत्य मम शृङ्गेषु विश्रमस्व यथा सुखम् राघवस्य कुले जातैरुदितः परिवर्धितः उदिध you have udadhi is not there राघवस्य कुले जातैरुदधिः परिवर्धितः निपत्य मम शृङ्गेषु सुखं विश्रम्य गम्यताम् राघवस्य कुले जातैरुदधिः परिवर्धितः that the dhi that you have to practice alpa prana mahaprana सत्त्वां रामहिते युक्तं प्रत्यर्चयति सागरः सत्त्वां रामहिते युक्तं प्रत्यर्चयति सागरः कृते च प्रतिकर्तव्यमेष धर्मः सनातनः कृते च प्रतिकर्तव्यमेष धर्मः सनातनः सत्त्वां रामहिते युक्तं प्रत्यर्चयति सागरः कृते च प्रतिकर्तव्यमेष धर्मः सनातनः वेरी गुड सत्त्वां रामहिते युक्तं प्रत्यर्चयति सागरः कृते च प्रतिकर्तव्यमेष धर्मः सनातनः सत्त्वां च प्रति टू द्वित्वास् ओवर देयर सोऽयं तत्प्रतिकारार्थी त्वत्तः सम्मानमर्हति सोऽयं त्वत्प्रतिकारार्थी त्वत्तः सम्मानमर्हति त्वन्निमित्तमनेनाहं बहुमानात् प्रचोदितः त्वन्निमित्तमनेनाहं बहुमानात् प्रचोदितः सोऽयं त्वत्प्रतिकारार्थी त्वत्तः सम्मानमर्हति त्वन्निमित्तमनोनाहं बहुमानात् प्रचोदितः
सोऽयं तत्प्रतिकारार्थी त्वत्तः सम्मानमर्हति त्वन्निमित्तमनेनाहं बहुमानात् प्रचोदितः. Your last verse. योजनानां शतं चापि कपिरेष खमाप्लुतः. Is that the second line, Varshaji? Sorry, I've gotten the wrong order here then. Then for us, the I've got- second line is Tavasanushu Vishranta. What is your first line? It says Tishthatvam Harishadulamai Vishramya Gamyatam. So that I is leave for the that and I'll next. go to the second. Okay, So they that might have- is the second line, second word, 116 verse, Tishthatvam Harishardula. What is the next verse for you? Tavasanushu Vishranta Shesham So now you Prakramatami. do the two lines like this. Yojanana, first line, and Tavasanushu, the second line. Yojananam shatanchapi kapiresha khamaplutah. Yojananam shatanchapi kapiresha samaplutah. Okay. Samapluta over here, Khamapluta is that. Tavasanushu Vishranta Shesham Prakramatamiti. Tavasanushu Vishranta Shesham Prakramatamiti. Yojananam shatanchapi kapiresha samaplutah. Tavasanushu Vishranta Shesham Prakramatamiti. Thank you, Shobhaji. Lalitama, you removed your hand or you would chant or no? Okay, you were there. You didn't lower your hand. No. Okay, come over. Thank you, Shobhaji. Next 10 verses. Tishthatvam Harishardulamai Vishramya Gamyatam. तिष्ठत्वं हरिशार्दूलमयि विश्रम्य गम्यताम् Tadidang gandhavatsvadu kandamoola bahu. तदिदङ्गन्धवत्स्वादु गन्धमूलफलं बहु तिष्ठत्वं हरिशार्दूलमयि विश्रम्य गम्यताम् तदिदङ्गन्धवत्स्वादु गन्धमूलफलं बहु तिष्ठत्वं हरिशार्दूलमयि विश्रम्य गम्यताम् तदिदङ्गं धवत्स्वादु कन्दमूलफलं बहु तदास्वाद्य हरिश्रेष्ठ विश्रान्तोऽथ गमिष्यसि तदा स्वाद्य हरिश्रेष्ठ विश्रान्तोऽथ गमिष्यसि अस्माकमपि सम्बन्धः कपि मुख्यत्वयास्ति वै अस्माकमपि सम्बन्धः कपि मुख्यत्वयास्ति वै तदा No, that one is also there in the 170. प्रख्यातस्त्रिषु लोकेषु महागुणपरिग्रहः प्रख्यातस्त्रिषु लोकेषु महागुणपरिग्रहः तदा स्वाद्य हरिश्रेष्ठ विश्रान्तोऽथ गमिष्यसि अस्माकमपि सम्बन्धः कपि मुख्यत्वयास्ति वै प्रख्यातस्त्रिषु लोकेषु महागुणपरिग्रहः तदास्वाद्य हरिश्रेष्ठ विश्रान्तोऽथ गमिष्यसि अस्माकमपि सम्बन्धः कपि मुख्यत्वयास्ति वै मुख्यत्व there is a द्वित्वा there प्रख्यातस्त्रिषु लोकेषु महागुणपरिग्रहः वेगवन्तः प्लवन्तो ये प्लवगामारुतात्मज वेगवन्तः प्लवन्तो ये प्लवगा मारुतात्मज तेषां मुख्यतमं मन्ये त्वामहं कपिकुञ्जर तेषां मुख्यतमं मन्ये त्वामहं कपिकुञ्जर वेगवन्तः प्लवन्तो ये प्लवगा मारुतात्मज तेषां मुख्यतमं मन्ये त्वमहं कपिकुञ्जर त्वामहं sorry Twamaha means you said, Twamaham means to you I.
Both are different words. तेषां मुख्यतमं मन्ये त्वामहं कपिकुञ्जर वेगवन्तः प्लवन्तो ये प्लवगामारुतात्मज तेषां मुख्यतमं मन्ये त्वामहं कपिकुञ्जर अतिथिः किल पूजार्हः प्राकृतोऽपि विजानता अतिथिः किल पूर्जाहः प्राकृतोऽपि विजानता So mark over there. Atithih kila. Thi kila. Okay. Over there it is little tricky. Dharman jidnyasamanena kim punaryadrisho bhavan. धर्मं जिज्ञासमानेन किं पुनर्यादृशो भवान् अतिथिः किल पूजार्हः प्राकृतोऽपि विजानता धर्मं जिज्ञासमानेन किं पुनर्यादृशो भवान् अतिथिः किल पूजार्हः प्राकृतोऽपि विजानता धर्मं जिज्ञासमानेन किं पुनर्यादृशो भवान् त्वं हि देववरिष्ठस्य मारुतस्य महात्मनः त्वं हि देववरिष्ठस्य मारुतस्य महात्मनः पुत्रस्तस्यैव वेगेन सदृशः कपिकुञ्जर पुत्रस्तस्यैव वेगेन सदृशः कपिकुञ्जर त्वं हि देववरिष्ठस्य मारुतस्य महात्मनः पुत्रस्तस्यैव वेगेन सदृशः कपिकुञ्जर त्वं हि देववरिष्ठस्य मारुतस्य महात्मनः पुत्रस्तस्यैव वेगेन सदृशः कपिकुञ्जर पूजिते त्वयि धर्मज्ञे पूजां प्राप्नोति मारुतः पूजिते त्वयि धर्मज्ञे पूजां प्राप्नोति मारुतः तस्मात् त्वं पूजनीयो मे शृणु चाप्यत्र कारणम् तस्मात् त्वं पूजनीयो मे शृणु चाप्यत्र कारणम् पूजिते त्वयि धर्मज्ञे पूजां प्राप्नोति मारुतः तस्मात् त्वं पूजनीयो मे शृणु चाप्यत्र कारणम् पूजिते त्वयि धर्मज्ञे पूजां प्राप्नोति मारुतः तस्मात् त्वं पूजनीयो मे शृणु चाप्यत्र कारणम् पूर्वं कृतयुगे तात पर्वतः पक्षिणो भवन् पूर्वं कृतयुगे तात पर्वताः पक्षिणो भवन् तेऽपि जग्मुर्दिशः सर्वा गरुडा इव वेगिनः तेऽपि जग्मुर्दिशः सर्वा गरुडा इव वेगिनः पूर्वं कृतयुगे तात पर्वताः पक्षिणो भवन् तेऽपि जग्मुर्दिशः सर्वा गरुडा इव वेगिनः पूर्वं कृतयुगे तात पर्वताः पक्षिणो भवन् तेऽपि जग्मुर्दिशः सर्वा गरुडा इव वेगिनः ततस्तेषु प्रयातेषु देवसङ्घासहर्षिभिः ततस्तेषु प्रयातेषु देवसङ्घासहर्षिभिः ततस्तेषु प्रयातेषु देवसङ्घासहर्षिभिः भूतानि च भयं जग्मुस्तेषां पतनशङ्कया भूतानि च भयं जग्मुस्तेषां पतनशङ्कया ततस्तेषु प्रयातेषु देवसङ्घासहर्षिभिः भूतानि च भयं जग्मुस्तेषां पतनशङ्कया ततस्तेषु प्रयातेषु देवसङ्घासहर्षिभिः भूतानि च भयं जग्मुस्तेषां पतनशङ्कया. Mark this verse, little efforts are needed. Teshu prayateshu dvitva prayateshu, again a murdhani shakara. Devasanghas, that gha is a mahaprana, dirgha sound. Visargas also sakara, and then sahar shibhihi. Shri murdhani and bhi mahaprana and rasva sound. So the whole line is a little attention seeking line.
ततस्तेषु प्रयातेषु देवसङ्घासहर्षिभिः. In one breath also you have to hold so many things. भूतानि च भयं जग्मुस्तेषां पतनशङ्कया ततः क्रुद्धः सहस्राक्षः पर्वतानां शतक्रतुः. ततः क्रुद्धः सहस्राक्षः पर्वतानां शतक्रतुः पक्षांश्चिच्छेदवज्रेण ततः शतसहस्रशः. पक्षांशिच्छेदवज्रेण ततः शतसहस्रशः ततः क्रुद्धः सहस्राक्षः पर्वतानां शतक्रतुः पक्षांशिच्छेदवज्रेण ततः शतसहस्रशः ततः क्रुद्धः सहस्राक्षः पर्वतानां शतक्रतुः पक्षांश्चिच्छेदवज्रेण ततः शतसहस्रशः. Mark this also, so many things are ततः क्रुद्धः महाप्राण सहस्राक्षः पर्वतानां शतक्रतुः द्वित्वा पक्षां अनुस्वारा वकारा पक्षांश्चिच्छेद छ महाप्राण वज्रेण ततः शत सहस्र sh and sa, when they come together we miss and we interchange sh and sa because those are sibilant sounds, so we have to be mindful over that. Sa tatah kruddha sahasrakshah parvataanaam shatah kratuh pakshamchichcheda vajrena tatah shata sahasrashah. Last verse for you, Lalitama. Samamupagatah kruddho vajramudyamya devarat. समामुपगतः क्रुद्धो वज्रमुद्यम्य Not upper, upa. समामुपगत it is given. Yes, correct. समामुपगतः क्रुद्धो वज्रमुद्यम्य देवराट् ततोऽहं सहसा क्षिप्तश्वसनेन महात्मना. ततोऽहं सहसा क्षिप्तश्वसनेन महात्मना समामुपगतः क्रुद्धो वज्रमुद्यम्य देवराट् ततोऽहं सहसा क्षिप्तश्वसनेन महात्मना. Thank you, Laritama. समामुपगतः क्रुद्धो वज्रमुद्यम्य देवरात् ततोऽहं सहसा क्षिप्तश्वसनेन महात्मना. Pushpaji has kept her camera off and hands on, probably in her clinic patient has come. Venkateshji, we will see how many you would cope up with your speed and according. So we may not do 10 verses for you because of also the time constraint and also how much it's possible for you, that much only we will target. Asmin lavanato ye cha prakshiptah plavagotama. अस्मिन् लवणतो ये च प्रक्षिप्तः प्लवङ्गोत्तमा. Prakshipta, cha will have a dvitva sound. Gupta pakshah samagrascha tava pitrabhirakshitah. गुप्तपक्षः समग्रश्च तव पित्राभिरक्षितः अस्मिन् लवणतो ये च प्रक्षिप्तप्लवङ्गोत्तमा गुप्तपक्षः समग्रश्च तव पित्राभिरक्षितः. अस्मिन् लवणतो ये च प्रक्षिप्तः प्लवगोत्तम गुप्तपक्षः समग्रश्च तव पित्राभिरक्षितः ततोऽहं मानयामि त्वां मान्योऽसि मम मारुते. मानयामि त्वां मान्योऽसि मम मारुते. Manayami tvam dvitva manyosi. C is short. We have to be mindful of those. Tvayamamaisha sambandha kapi mukhya mahagunah. त्वयामैष सम्बन्धः कपि मुख्य महागुणः ततोऽहं मानयामि त्वां मन्योऽसि मम मारुते. त्वयामैष सम्बन्धः
कपिमुख्य महागुणः sorry. ततोऽहं मानयामि त्वां मान्योऽसि मम मारुते त्वया ममैष सम्बन्धः कपिमुख्यमहागुणः अस्मिन्नेवं गते कार्ये सागरस्य ममैव च अस्मिन्नेवं कार्ये सागरस्य ममैव च प्रीतमनः कर्तुं त्वमर्हसि महामते प्रीतिं प्रीतमनः कर्तुं त्वमर्हसि महामते त्वमर्हसि. I think I missed some pronunciation there. Okay, go ahead. अस्मिन्नेवं गते कार्ये सागरस्य ममैव च प्रीतिं प्रीतमनः कर्तुं त्वमर्हसि महामते त्वमर्हसि. अस्मिन्नेवं गते कार्ये सागरस्य ममैव च प्रीतिं प्रीतमनः कर्तुं त्वमर्हसि महामते. I know I'm missing. त्वमर्हसि महामते. त्वमर्हसि महात्मते. Okay, something I'm missing over there. त्वमर्हसि. त्वमर्हसि महामते. त्वमर्हसि महामते. Mark that word over there. It is taking attention. श्रमं मोक्षय पूजां च गृहाण हरिसत्तम मोक्षय पूजां च गृहाण हरिसत्तम प्रीतिं च मम मान्यस्य प्रीतोऽस्मि तव दर्शनात् प्रीतिं च मम मान्यस्य प्रीतोऽस्मि तव दर्शनात् श्रमं मोक्षय पूजां च गृहाण हरिसत्तम प्रीतिं च मम मान्यस्य प्रीतोऽस्मि तव दर्शनात् श्रमं मोक्षय पूजां च गृहाण हरिसत्तम प्रीतिं च मम मान्यस्य प्रीतोऽस्मि तव दर्शनात् एवमुक्तः कपिश्रेष्ठस्तन्न गोत्तममब्रवीत् एवमुक्तः कपिश्रेष्ठस्तन्न गोत्तममब्रवीत् प्रीतोऽस्मि कृतमातिथ्यं मन्युरेषोपनीयताम् तोऽस्मि कृतमातिथ्यं मन्युरेषोपनीयताम् एवमुक्तः कपिश्रेष्ठस्तन्न गोत्तममब्रवीत् प्रीतोऽस्मि कृतमातिथ्यं मन्युरेषोपनीयताम्. All the Mahapranas Krutamaatityam, the third Mahaprana and all has to come. Evamuktah kapishreshthastangna gautamamabravit Pritosmi Krutamaatityam Manyureshopaniyata. Thank you, Venkateshji. We'll stop over here with 5 verses for you. Good, not bad. We have done few verses. We have got 70 plus 13, 83 verses more to complete the chapter. Next week, can you all come join little early so that we can complete the chapter before I travel? Yes? Yes, Varshaji. Yeah, this is a 5:30 session, maybe about 45 minutes before. So we calculate 2 hours class because we will take daily Gitas 15 minutes. So at 4:45 India time, can we? Anybody has any problem? 5 o'clock should have been sufficient, but I'm taking the 15 minutes also little buffer time. We have completed 40 verses today. No, 45 verses today. In about an hour and a half's time, hour and 15 minutes. So hour and 15 minutes should be fine, but still 15 minutes more. 4:45, can we keep? You all can join.
next week 4:45 session so that we complete the chapter. Because the break is little longer and I'm not sure how I'm in June I'm holding or not. Then we have one chapter to revise and chant and keep it in our parayan. And 200 plus verses, by that time everybody should be chanted and easy for all to chant also. We should target like that. Okay. Then read the meaning and keep and all. I'll post the full chapter chanting before I leave. So the reference would be there. Okay, let's end today's session before the daily Gita would start. Om Purnamadav Purnamidam Purnat Purnamudachyate Purnasya Purnamadaya Purnameva Vashishyate Om Shanti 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 Harihi Om Shri Gurubhyo Namaha Harihi Om Shri Sita Ramachandra Arpanamastu. Hari Om everyone. Thank you. See you all next week, 45 minutes before time. Thank you, Ushaji. Thank you, Asha. Thank you. Thank you, Harshaji. Thank you. Hari Om. Hari Om.